विषईलते मानशीर्याः अमित्रः पुत्रः दस्युः च विश्वावसो न्याफलात्मन्नः त्वं हिमन्यो विभूत्योया स्वयंभूद्भावोऽभिमातिशाः विश्वदर्शनिस्सहरिस्सः भागस्तन्नवपरेतोऽस्मिदभकृत्वा प्रदेतः अयन्ते अस्युपमेख्यर्वान् प्रतीतेन सहुरे विश्वधायः मन्या वज्रन्नभिमामाववृत्स्वहना वदस्योऽन्धतपोऽध्यापे अभिप्रेहि दक्षिणतो भवामेधा वृत्राणि जङ्घना बभूरि जुहोमिते धरुणम् मध्वो अग्रमुभावुपांशु प्रथमाभिभावा त्वया मन्यो सरधमारुजन्तो अर्षमाणा सदृशिता मरुत्वः तिग्मेशवायुधारम् दिशानाभिप्रयौ धुनरो अग्निरूपाः अग्निरिव मन्यात्विषितः सहस्वरेणानीर्नः सहुरे हूतयेधि हत्वा शत्रून् विभजस्व वेदो निमानो विमृधो नदस्व सहस्वमन्यो अभिमातिमस्मे रुजन् रुनन् प्रमुरनन् शत्रूनो युग्रन्थे पाजो नन्वारुरुद्रे वशीवसन्नयसजेकजत्वम् एको बहूनामसि मन्यवेलितो विषं युतजे संधिजाति अकृत्तरुक्त्वया ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रम् धारयताम् ध्रुवम् ध्रुवेण हविषा तस्मै देवादिब्रवन्न अयम् च ब्रह्मणस्पतिः पर्वतजिवा विचाचलिः इन्द्रजिवेह ध्रुवस्तिष्ठा इह राष्ट्रमुधारय अभितिष्ठपृतन्यतः अधरे सन्तु शत्रवः इन्द्रजिवौ वृत्रः तिष्ठा अपः क्षेत्राणि सञ्जयन् इन्द्रयेण मदे धरतु ध्रुवम् ध्रुवेण हविषा तस्मै देवादिब्रवन्न अयम् च ब्रह्मणस्पतिः अयम् मुहूर्तः सुमुहूर्तोऽस्तु सूर्यकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्तानुकूलता फलसिद्धिरस्तु। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यौ विन्दे जङ्गामश्वं पुरुषाणः अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपक्वये सीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारां ज्वलन्तीं धृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवन्तां तामिहोपक्वये श्रियो चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारा तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य तां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः
तस्य फलानि तपसानुदन्तु मायात्तराजास्य वाक्या अलक्ष्मीः उपैतुमान् देवसखकीर्तिश्च मणिनाथः प्रातर्भूतोऽस्ति राष्ट्रेऽस्मिन् कीर्तिवृद्धिम् ददातु मे क्षुत्पिपाशामलां ज्येष्ठावलक्ष्मीर्नाशयाम्यहो अभूतिमसवृद्धिं च सर्वान् निर्नुदवे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टाङ्गरीषिणी ईश्वरी गुरु सर्वभूतानां त्वये श्रियो मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनागोरोपवन्नस्य मयश्रेष्ठजतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रदन्तु निग्धानि निक्लेतवस मे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः आर्द्रां यक्कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषान् यश्चुचिप्रयतो भूत्वा जुहुजादाद्यमन्वहौ श्रियः पञ्चदशश्रञ्ज श्रीकामः सततं आनन्दः कर्दमश्चैव चिक्लेत विश्रुताः रषयस्ते त्रयः पुत्रा स्वयं श्रीदेवी देवता पद्मानने पद्मभूरो पद्माक्षे पद्मसम्भवे त्वं मां भजस्व पद्माक्षे येन सौख्यं लभाम्यहो अश्वदायी च गोदायी धनधारी महाधने धनं मे जुषतां देवीं सर्वकामार्थसिद्धये అయిపోయిందండి హారం ఇచ్చారు పుష్పాలు ఇచ్చారు పూరం ఓం హ్రీశ్చ తే లక్ష్మీశ్చ పత్న్యో అహోరాత్రే పార్శ్వే నక్షత్రాని రూపం అశ్వినౌ వ్యాప్తం ఇష్టం మనిషానా అమం మనిషానా సర్వం మనిషానా सम्राजं च विराजं चाभिश्रीर्याचरो गृहे लक्ष्मीराश्च मुखे दयामास गोसृजामसे मण्डपस्थितावाहितेभ्यः सर्वाभ्यो देवताभ्यो नमः नीराजनं दर्शयामि नमस्करोमि विष्णवे चरन्निर्वपते यज्ञो वै विष्णुः यज्ञदेवां ततः प्रतिष्ठते श्रोत्रजुहोते विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठायै स्वाहेते नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् सप्ताद्रीशाय विद्महे वेङ्कटेशाय धीमहि तन्नः श्रीनिवासः प्रचोदयात् यो वेदादोश्वरः प्रोक्तो वेदान्तेजः प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्य महेश्वरः
यो वेदान् ब्रह्मणो वेदावृतेना वृदान्वरे तस्मै ब्रह्मज ब्रह्माजायुः कीर्तिं व्रजान् ददुः भागदेयेनैवेनं प्रणयते ब्राह्मणायुषेयमुद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिवृद्धरति यावदेर्वै देवतास्ताः सर्वा वेदविधि ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविभ्यो दिवे दिवे नमस्कुर्यान्ना श्रीलङ्कीर्तने देता इव देवता प्रीणाति शैलाधिप एव दैवतन्नः वृषभाद्रीश्वर एव दैवतन्नः हरिशैलाधिप एव दैवतन्नः भगवान् वेङ्कट एव दैवतन्नः श्रीनिवासः परदैवतन्नः श्रीनिवासः वीरलक्ष्मीः हृदयसरसिजे भूतकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिल गुणगणाडम्बरे कीर्तिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः मगधु विजयतां सर्वसाम्राज्यलक्ष्मीः कान्ताय कल्याणनिधनेर्धनेद्धिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलौ महद्यो नमः स्वस्ति मंत्रार्धा सत्या सबला सन्विति तत्र भवन्त श्रीमन्तो महान्तोऽनुगृह्णन्तु वेदोक्तं परिपूर्णं दीर्घमायुष्यं भूयास्तामिति तत्र भवन्त श्रीमन्तो महान्तोऽनुगृह्णन्तु अरुन्धती वसिष्ठा विव सकल धर्म कर्माचरणो भूयास्तामिति तत्र भवन्त श्रीमन्तो महान्तोऽनुगृह्णन्तु लक्ष्मी नारायण योगोर्योग युवयोगो भूयास्तामिति तत्र भवन्त श्रीमन्तो महान्तोऽनुगृह्णन्तु सची पुरन्दरयोर्वाणी हिरण्यगर्भयोरति मन्मदयो दिव्यमिदनयोगो योग युवयोगो भूयास्तामिति तत्र भवन्त श्रीमन्तो महान्तोऽनुगृह्णन्तु निलिम्बिक कुतुकु सम्पादक दण्डनवन चन्दनतरु चम्पक चाम्पेय प्राससेवा नवमल्लिक वकुलगुणयमालती पारुयात नीलोत्पलादि सुमन सन्दोह भासमान मन्देन्दिवर्ष्यन्दमान मधुपराह्लादमान तुंदिल दीर्घिका चतुर संसु कलहंस मधुवशंस युवजन कुतुकतितांसु कुतुक भर जट पटरट विकटित विकटत तत्र भवन्त श्रीमन्तो महान्तोऽनुगृह्णन्तु अद्यानुष्ठिते नंदमूरी तारक रामाराव ट्रस्ट भवन शंकुस्थापन महोत्सव शुभकर्मणि संभवत्यपि मंत्रलोपे तंत्रलोपे क्रियालोपे भक्तिलोपे शक्तिलोपे सर्वं सांगम न्यायमनुषितं भूयात् तत्र भवन्त श्रीमन्तो महान्तोऽनुगृह्णन्तु अखिलाण्डकोटि ब्रह्माण्डनायकस्य श्रियपदेपुरधरस्य भगवतो नारायणस्य श्रीयमानमदयहृदयालनिवासस्य सर्वशक्ते सर्वनियामकस्य श्रीभूनीलाकल संवाक्ष्यमान नलिन जल युगलस्य वैखानस प्रशंसमान पंचविध व्यूहात्मकस्य शेषाचल क्षेत्र निवासिनः श्रीभू समेत वेंकटेश्वर स्वामी परिपूर्ण अनुग्रह प्रसाद सिद्धिरस्तु आचंद्रार्कं वंशाभिवृद्धिरस्तु तथास्तु रोचनो रोचमान शोभन शोभमान कल्याणः शतमानं भवति शताय पुरुषस्य तेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति श्रीकान्ताय कल्याणनिधनेर्धनेद्धिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् शुभगं शुभम् నమస్తే అమ్మా బాగున్నామ్మా కులాసమ్మా చాలా సంతోషం మీరు వచ్చిన తర్వాత రాష్ట్రం మొత్తం పండగగా ఉంది మా గుంటూరు అంతా గుంటలు ఉండేవి అసలు ఇప్పుడు ఒక్క గుంట కూడా లేదు
ఎంత ఆనందపడుతున్నారు ప్రజలందరూ కూడా. రామరాజ్యం వచ్చింది అన్నట్టుగా ఉంది.